नमो नमः महोदय। सर्वेभ्यः प्रणामः। अद्य एका प्रोफेसर ज्योति महोदया दृश्यते। सा कुतः अस्ति? स्वपरिचयं दास्यति किम्? प्रोफेसर ज्योति वाग्। प्रोफेसर ज्योति महोदयाः कृपया स्वकीयं परिचयं ददतु इदानीं। यदि इच्छा अस्ति नेच्छा अस्ति तर्हि नापि भवेत्। यतोहि इदं तु रहस्यात्मकं किमपि नास्ति, अत एव यदि परिचयं न दातुम् इच्छति तर्हि न भवेत्। भवतु, आरम्भः भवेत्। अस्तु महोदय, निवेदयामि इदानीम्। अस्यां 10-रूप्यकक्षायाम् अस्याः प्रारम्भे अद्यतनं मङ्गलाचरणं कर्तुम् अहं श्रीमतः राम अचल महोदयान् सादरं निवेदयामि। एते महोदयाः सम्प्रति बालिका +2 विद्यालये मधुपुरे देवगृहजनपदे +2 शिक्षकरूपेण कार्यं कुर्वन्तः सन्ति। संस्कृतभारत्याम् एते महोदयाः देवगृहजनपदस्य सहसंयोजकाः सन्ति। इदानीं मङ्गलाचरणार्थम् अहं महोदयान् निवेदयामि। महोदयाः। सर्वेभ्यो नमो नमः। ध्वनिमायाति पप्पू महोदय? आं महोदय, आयाति। सम्यक् आगच्छति। ब्रह्मालवालं भुवनैकपालं यशो विशालं ब्रह्मालवालं भुवनैकपालं। हरि ओम जी आचार्य। पुनः एक बार आरम्भतः सम्यक् ध्वनि सम्यक् नासीत्। ध्वनि आगच्छति अधुना? पुनः एक बार। आम्। ब्रह्मालवालं नागच्छति? आगच्छति इदानीं। हरि ओम्। ब्रह्मालवालं भुवनैकपालं यशो विशालं शिशुपालकालं संसार माया मतिमोहजालं बालं मुकुन्दं शिरसा नमामि। बालं मुकुन्दं शिरसा नमामि। नमो नमः। धन्यवादाः महोदयाः। इदानीं अस्यां 10-रूप्यकक्षायाम् अद्यतनव्याख्यानस्कृते अहं आचार्यान् महोदयान् सादरं निवेदयामि। महोदयाः। धन्यवादः। राम अचल जी, अनवधानतया यदा कदापि वयम् उच्चारणे दोषं कुर्मः, आम्, भवान् अपि जानाति, तथापि दोषः एकः सञ्जातः। प्रारम्भे भवान् ब्रह्मा इति उक्तवान्। अस्य उच्चारणं भवान् जानाति। ब्रह्म इति शब्दः अस्ति, ब्रह्मा इति शब्दः अस्ति, ह पूर्वम् अस्ति, तदनन्तरं म अस्ति। पूर्वं म न भवेत्, म इत्यस्य उच्चारणं पूर्वं न भवेत्। ब्रह्मा इति भवेत्, ब्रह्मा इति न भवेत्। भवान् जानाति, परन्तु अनवधानतया अत्र
अशुद्धि जाता इति। अस्तु शोभनं, बहु सम्यक् मङ्गलाचरणम् आसीत्। अस्तु अग्रे अद्य ये विषयाः सन्ति तेषां ज्ञानं भवेत्। सम्प्रति विध्यङ्गानां विवेचनं जायते। तर्हि विध्यङ्गेषु कानिचन अङ्गानि अस्माभिः दृष्टानि सन्ति, यथा अत्र अवलोकितम् इति जातम् आसीत्। यत्र आगच्छति यत् केन प्रकारेण पुष्पक विमानेन रामः आगच्छति, पुनश्च बहिः एव विमानं संस्थाप्य सः पद्भ्यामेव अयोध्यायां प्रवेशं करोति, परन्तु मध्ये सः भरतं प्राप्नोति। सः न जानाति स्म यत् इत्थं भरतेन सह मेलनं भविष्यति, तर्हि इत्थं यदि नाटकेषु कश्चित् अंशः आगच्छति तत्र अवलगितम् इति। अस्तु अन्यपि एकम् उदाहरणम् आगतम् आसीत्। अस्तु भवतु नाम। अग्रे अस्ति प्रपञ्चः इति। प्रपञ्चः अस्य परिभाषा अस्ति असद्भूतं मिथः स्तोत्रम् प्रपञ्चो हास्यकृन्मतः। असद्भूतं सद्भूतम् असद्भूतम् इति अस्माभिः बारम्बारं वेदान्त दर्शने ज्ञातमस्ति। असद्भूतायां रज्जौ इति। तर्हि रज्जौ सर्पप्रतीतिः असत् भवति, तर्हि असद्भूतं। वस्तुतः सत् नास्ति, सत्यं सम्यक् नास्ति, सत्यं नास्ति, परन्तु तादृशं मिथः स्तोत्रं प्रपञ्च हास्यकृन्मतः। मिथः स्तोत्रं परस्परं स्तोत्रं स्तुतिगानं कस्यापि प्रशंसा येन हास्यकृन्मतः हास्यम् उत्पाद्यते। एतादृशी प्रशंसा, या प्रशंसा वस्तुतः प्रशंसा नास्ति, परन्तु प्रशंसा रूपेण उच्यते। किमर्थं? हास्योत्पादनार्थं। तर्हि इत्थं यद् वाक्यं भवति तत् प्रपञ्च इति विध्यङ्गरूपेण उच्यते। यथा अत्र उदाहरणम् अस्ति कर्पूरमञ्जर्याः। तत्र कर्पूरमञ्जर्यां भैरवानन्दः यः अस्ति सः कथयति। भैरवानन्दः यः अस्ति सः कौल सम्प्रदायस्य अस्ति। कौल सम्प्रदायः वस्तुतः शैवानां सम्प्रदायः अस्ति। शैवानां सम्प्रदायेषु अनेके सम्प्रदायाः सन्ति। तत्र आगम प्रामाण्ये यामुनाचार्येण चत्वारः शैवाः उक्ताः सन्ति। तेषु कौल सम्प्रदायः अपि एकः अस्ति। कौल सम्प्रदायः यः भवति स एव दार्शनिक नाटकेषु सोमसिद्धान्त रूपेण सोमसिद्धान्ती रूपेण उक्तः अस्ति। अघोर सम्प्रदायः यः कथ्यते सः कौल सम्प्रदायः। तर्हि वस्तुतः अघोर सम्प्रदायः यः अस्ति सोऽपि सम्प्रदायः सामान्यः नास्ति, परन्तु तस्य वयं वर्णनं प्राप्नुमः। तत्र तस्मिन् वर्णने वस्तुतः तस्य विकृताः अंशाः एव प्रतिपादिताः भवन्ति। अन्यथा कौल सम्प्रदायस्यापि महत्त्वम् अस्ति। अस्तु सः विषयः भिन्नः अस्ति। तर्हि एषः भैरवानन्दः किं कथयति?
तत्र प्रशंसा रूपेण उच्यते, परन्तु तत्र तु प्रशंसा नास्ति, दुःशंसा अस्ति, परन्तु तत्र हास्यस्य उत्पादनं भवति। अतएव एतादृशं वाक्यं प्रपञ्चः इति सः कथयति। अच्छा, कर्पूरमञ्जरी नाटकम् अस्ति अथवा किञ्चित् भिन्नं? कोऽपि कथयिष्यति? नाटकं प्रकरणं षट्टक अस्ति, महोदय षट्टक अस्ति। षट्टकस्य किं लक्षणमस्ति? मुख्यतया विस्तरेण न। तत्र भाषा महोदय किञ्चित् भिन्ना भवति, पैशाची इत्यादिकं वा? भाषा प्राकृत भाषा भवति, नाटिकावदेव षट्टकं भवति। यथा नाटिका भवति तथैव प्राकृत भाषायां लिखितं षट्टकं। तर्हि तत् षट्टकम् अस्ति। किञ्चित् कथयितुम् इच्छति किम् पाण्डे महोदय? जवनिका तर्हि नहीं, जवनिका तत्र भवति। तत्र षट्टकेषु जवनिका पातः क्रियते, अत एव तत्र अङ्काः न भवन्ति, अपि तु जवनिका इति इत्यस्य उल्लेखः तत्र जायते। सः भिन्नः भवतु। तर्हि अत्र सः सम्पूर्ण रूपकं प्राकृतभाषायाम् अस्ति। अतएव भैरवानन्दः अपि कथयति, तस्य प्राकृत किमस्ति? रण्डा चण्डा दीक्षिता धम्मदारा मज्जं मंसं विज्जये खज्जये अ भिक्षा भोज्यं चम्मखण्डं च सेव्य कोलो धम्मो कस्सनो ओयिरम्मो। यदि वयं किञ्चित् श्रमं कुर्मः तदा प्राकृतस्य ज्ञानमपि कर्तुं शक्यते। किञ्चित् काठिन्यमस्ति, तथापि तेन ज्ञानं भवितुम् अर्हति। अस्तु, अत्र संस्कृते छायानुवादः अस्ति। रण्डा चण्डा दीक्षिता धर्मदारा मद्यं मांसं पीयते खाद्यते च भिक्षा भोज्यं चर्मखण्डं च शय्या कौलो धर्मः कस्य न भवति रम्यः। सः कथयति यत् कौलो धर्मः कस्य न भवति रम्यः। कः कौल धर्मे गण इष्यते? सर्वे कौल धर्मं स्वीकर्तुम् इच्छन्ति इति। यतोहि कौल धर्मे किमस्ति? तत्र रण्डा चण्डा इत्यादयः दीक्षिताः धर्मदाराः भवन्ति। दीक्षिताः अर्थात् सन्यासी रूपेण याः दीक्षिताः भवन्ति, यः स्त्रियः तत्र धर्मदारा रूपेण भवन्ति। दारा अर्थात् पत्नी। दारा शब्दः अपि सर्वदैव पुल्लिङ्गे बहुवचने च भवति। पुल्लिङ्ग शब्दः अस्ति दारा शब्दः। तर्हि धर्मदारा रूपेण एताः सहजतया प्राप्यन्ते। पुनश्च मद्यं मांसं पीयते खाद्यते च। मद्यमपि प्राप्यते, मांसमपि प्राप्यते, पीयते खाद्यते च। भिक्षा भोज्यं किमपि करणीयं न भवति, गत्वा भिक्षा स्वीक्रियते, तेनैव भिक्षा प्राप्यते, तेनैव जीवनं चलति। चर्मखण्डं च शय्या, कुत्रापि यत्र कुत्रापि चर्मखण्डः अपि मिलति, तत्रापि शयनं क्रियते। अतएव एतादृशं यद् भवति तत् धर्म कैः न स्वीकार्यमस्ति। अर्थात् सर्वे इत्थम् एतादृशं धर्मं स्वीकरिष्यन्ति इति। अनेन प्रकारेण
तत्र सः कौलधर्मस्य यद्यपि प्रशंसां करोति परन्तु तेन तु प्रशंसा न भवति अपि दुःशंसा एव भवति परन्तु अत्र हास्यस्य उत्पत्तिः जायते। अस्माकं शास्त्रकारैः हास्यस्य विवेचनं तत्र उदाहरणं दत्तमस्ति प्रायः इत्थम् आगच्छति भिक्षो मांस निषेवणं प्रकुरुसे। कोऽपि स्मरति श्लोकम्? भवतु। भिक्षो मांस निषेवणं प्रकुरुसे किन्तेन मद्यं विना मद्यं चापि तव प्रियं प्रियमहो वादांगनाभिः सह तासामर्थरुचिः कुतस्तव धनं चौर्येण द्यूतेन वा द्यूतेन चौर्येण वा। अत्र हास्यरसस्य उदाहरणरूपेण अयं श्लोकः प्रायः शास्त्रकारैः दत्तः अस्ति। तत्र किमस्ति द्वयोः वार्तालापः अस्ति। एकः पृच्छति यः भिक्षुः अस्ति सः उत्तरं ददाति भिक्षो मांस निषेवणं प्रकुरुसे। हे भिक्षु, हे सन्यासिन, किं त्वं मांसं खादसि? भिक्षो मांस निषेवणं प्रकुरुसे। तर्हि सः कथयति किन्तेन मद्यं विना, मद्यं विना मांसं न रोचते। भिक्षो मांस निषेवणं प्रकुरुसे किन्तेन मद्यं विना। विना महोदय आगत्य कथयति यत् शोले फिल्म मध्ये यत् अस्ति सः विषयः एतादृशः एव, तद्विषये कथयिष्यामि, भवन्तः सर्वे जानन्ति। भवतु तर्हि भिक्षो मांस निषेवणं प्रकुरुसे किन्तेन मद्यं विना मद्यं चापि तव प्रियं। मद्यमपि तव प्रियमस्ति किम्? मद्यं चापि तव प्रियं प्रियमहो वाराङ्गनाभिः सह। यदि वाराङ्गनाः प्राप्यन्ते, वेश्याः प्राप्यन्ते, तदा प्रियम् अधिकं भवति। तदा पृच्छति सः पुनः तासामर्थरुचिः। वाराङ्गनाः अपि रोचन्ते, कुतस्तव धनं? तर्हि धनं कुतः प्राप्नोति? तर्हि सः अन्ते कथयति द्यूतेन चौर्येण वा। द्यूतं क्रीडामि अथवा चौर्यं करोमि। इत्थं सः सन्यासी अस्ति, भिक्षुः अस्ति। तर्हि अत्र किमस्ति? यद्यपि प्रशंसामस्ति परन्तु वस्तुतः प्रशंसा नास्ति, परन्तु अत्र हास्यस्य उत्पत्तिः भवति। महोदय उक्तवती यत् शोले चलचित्र मध्ये एषः अमिताभ बच्चनः स्वकीयस्य मित्रस्य धर्मेन्द्रस्य विवाहार्थं मौसी पार्श्वे गच्छति, पुनः स तस्य प्रशंसां केन प्रकारेण करोति भवन्तः सर्वे प्रायः जानन्ति एव। तर्हि तत्र किमस्ति? इत्थमेव वार्तालापः अस्ति। अन्ते मौसी कथयति सर्वे गुणाः भवतः मित्रे सन्ति, तथापि भवान् कथयति यत् मम मित्रेण सह तस्याः विवाहः भवेत्, वासन्त्याः विवाहः भवेत्। तर्हि अत्र यथा अस्ति प्रसंगः, सः प्रसंगः प्रपञ्चः एव। इत्थं प्रपञ्चः, अस्यैव उदाहरणं प्रपञ्चरूपेण वक्तुं शक्यते। वस्तुतः चलचित्राणि यानि सन्ति तानि अपि नाट्यशास्त्रस्यैव तु किञ्चित् भिन्नतया विशिष्टतया उदाहरणरूपेण सन्ति।
प्रति बहु विकासः सञ्जातः अस्ति। अतएव तत्र आधुनिकानि चलच्चित्राणि यानि सन्ति तत्र नाट्यशास्त्रस्यैव उत्कृष्टं रूपं सम्प्रति प्राप्यते। एकस्मिन् दिवसे केनापि उक्तमासीत् यत् रङ्गमञ्चादि विषये अपि कदापि चर्चा भवेत्। मध्ये यदा समयः आगमिष्यति तद्विषये अपि कथयिष्यामि। तर्हि रङ्गमञ्चेषु तु एतादृशं दृश्यं भवति यत् लैव् इति साक्षात् दृश्यते, परन्तु चलचित्र यत् प्रदर्श्यते तत्र किं भवति, यदि सम्यक् नास्ति कट् क्रियते, परन्तु अत्र कट् कर्तुं न शक्यते। मया कदापि एकम् उदाहरणं दत्तमासीत्। अहं बहु शीघ्रतां न करोमि, कस्मिन्नपि विषये शीघ्रतां न करोमि, परन्तु यत् कथयामि तत् सर्वं तु ज्ञानस्यैव विषयः अस्ति। तत्र अहम् उदाहरणद्वयम् एकवारं दत्तवान् आसं, बहु पूर्वं सम्भवतः। तस्य पुनः स्मरणं करोमि। अनेके नूतनाः अपि अत्र सन्ति। यत् अभिज्ञानशाकुन्तले आगच्छति आपरितोषाद् विदुषां न साधु मन्ये प्रयोग विज्ञानं बलवदपि शिक्षितानाम् आत्मन्य प्रत्ययं चेतः। सः सूत्रधारः कथयति यद्यपि मया सर्वाणि पात्राणि सम्यक् रूपेण सज्जानि कृतानि सन्ति, तथापि यावत् पर्यन्तं मम नाट्यं समाप्तं न भविष्यति तावत् पर्यन्तं मम मनसि शंका विराजमाना भविष्यत्येव। अस्य उदाहरणद्वयं ददामि। भवन्तः सर्वे जानन्ति यत् भारतेन्दु हरिश्चन्द्रः हिंदी भाषायाः सम्भवतः प्रथमः नाटककारः अस्ति। यद्यपि केचन लिखितवन्तः स्युः, परन्तु यथा एषः प्रसिद्धः अभवत् तथा कोऽपि प्रसिद्धः नाभवत्। सः बहूनां नाटकानां रचयिता। तेन संस्कृतस्यापि बहूनि नाटकानि अनुदित रूपेण लिखितानि सन्ति। तस्यैव वैदिकी हिंसा हिंसा न भवति इति नाटकम् अस्ति, यस्मिन् विषये एकस्मिन् दिवसे चर्चा जाता आसीत्। सः यदा लेखनं करोति स्म नाटकानां, तर्हि तानि नाटकानि रङ्गमञ्चोपरि प्रदर्श्यन्ते स्म। वाराणस्यां सः निवसति स्म। वाराणस्यां नागरी प्रचारिणी सभा इति अस्ति, अधुनापि अस्ति। तस्यैव रङ्गमञ्चोपरि तस्य नाटकानि अभिनीयन्ते स्म। यदा सः सत्यहरिश्चन्द्र नाटकं लिखितवान् तदा तस्यापि अभिनयः भवेत् इति निर्णयः जातः। तस्य एकं मित्रम् आसीत्, राजा शिवप्रसाद सितारे हिंद महोदय। सः बहु निकटस्थम् आसीत्, परन्तु मित्रेष्वपि यदा कदापि कलहः जायते तस्मिन् समये राजा शिवप्रसाद सितारे हिंद महोदयेन सह तस्य कलहः आसीत्। परस्परं वार्तालापः नासीत्। यदा नाटकं लिखितं तदनन्तरं तस्य रङ्गमञ्चोपरि उपस्थापनम् आसीत्। कोऽपि गत्वा पृष्टवान् सितारे हिंद महोदय यत् किं भवान्
भागग्रहणं करिष्यति सः उक्तवान् कथं न करिष्यामि। तदा एषः विश्वामित्रः अभवत्। भारतेन्दु हरिश्चन्द्र हरिश्चन्द्रः अभवत्। नाटके यथा जानन्ति भवन्तः यत् केन प्रकारेण विश्वामित्रस्यैव कारणेनैव हरिश्चन्द्रः श्मशानवासिनः सेवकः जातः आसीत्। तस्य पत्नी शैव्या, तस्य पुत्रः रोहितः, रोहितस्य मृत्युः अभवत्, निधनम् अभवत्। तदनन्तरं तस्याः पार्श्वे किमपि नासीत्। सः अञ्चलस्य वस्त्रखण्डं स्वीकृत्य तत्रैव आच्छाद्य मृतं पुत्रं नीतवती श्मशानघाटे, श्मशानतटे। तत्र एषः सेवकरूपेण आसीत्। एषः याचितवान् यत् ददातु वस्त्रखण्डं। सा उक्तवती यत् पूर्णं वस्त्रमपि नास्ति, परन्तु भवती तु ततः अपि ददातु। इत्थं विश्वामित्रकारणात् एवं जातम् आसीत्। मध्ये किं जातम्? तस्य तत् नाटकं जायमानम् आसीत्, परन्तु जनाः इत्थं क्रुद्धाः अभवन् यत् विश्वामित्रोपरि उपानहानां वर्षां कृतवन्तः। रङ्गमञ्चोपरि उपानहानां भारः आगतः, नाटकम् अवरुद्धम्। परन्तु किञ्चित् कालानन्तरं विश्वामित्रः उपानहानां धारणं कृत्वा आगतः यत् अस्माकं नाटकं सफलं जातम्। यद्यपि नाटकम् अवरुद्धम् आसीत्, परन्तु नाटकस्य सफलता अनेनैव। एषा घटना मया मम पितृचरणेन श्राविता अस्ति। द्वितीयं नाटकं तु मया स्वयमेव दृष्टमस्ति। भारतीय नृत्यकला मन्दिरे पटनायां अभिज्ञान शाकुन्तलस्य चतुर्थाङ्कस्य अभिनयः आसीत्। तत्र आगच्छति यत् शकुन्तला यदा पतिगृहं प्रति गन्तुम् इच्छति, तस्मिन्नेव समये कोऽपि शिशुः मृगः आगत्य तस्य वस्त्रम् आकर्षति। ये नाटकस्य संयोजकाः आसन्, तैः तस्य व्यवस्था कृता आसीत्। पूर्वं तु सः सम्यक् करोति स्म, परन्तु यस्मिन् दिवसे नाटकम् आसीत्, अहमपि तत्र दर्शकरूपेण आसम्। तत्र महिमशालिनः राज्यपालाः अपि आसन्। अय्यङ्गर् महोदयः आसन्। अनन्तशयनम् अय्यङ्गर् महोदयः तत्र तस्मिन् समये राज्यपालाः आसन्, आन्ध्रप्रदेशस्य आसन्। तेपि उपविष्टाः आसन्। अभवत् किं यत् सः मृगः बहु चाकचिक्यं दृष्ट्वा दर्शक दीर्घातः एव पलायनं कृतवान्। अधुना चिन्तयतु,
नाटकम अवरुद्धम नासीत् परंतु तन्नाटकम नाटकम नाभवत्। अतएव रंगमंचोपरि यत् दृश्यम वस्तु भवेत् तत्र इत्थं निश्चयेन भवेत् यत् तत्र बाधा कापि नागच्छेत्। मया उदाहरणद्वयं दत्तं। प्रथमे उदाहरणे नाटकम् अवरुद्धम् आसीत् तथापि तत् नाटकं सफलं, रंगमञ्चदृष्ट्या तत् नाटकं सफलं। परन्तु इदं नाटकं यद्यपि चलायमानम् आसीत्, कदा व्यवधानं तत्र नाभवत्, परन्तु तस्मिन् कारुणिके दृश्ये ये दर्शकाः आसन् ते सर्वे हास्यं कृतवन्तः। तर्हि रङ्गमञ्चदृष्ट्या इदं नाटकं सफलं नाटकं नास्ति। तर्हि नाटकेषु यथा सः सूत्रधारः कथयति आपरितोषाद् विदुषां न साधु मन्ये प्रयोग विज्ञानं मया एषः प्रयोगः कृतः अस्ति केन प्रकारेण इदं नाटकं सम्यक् रूपेण भवेत्, परन्तु तत् प्रयोग विज्ञानम् अहं तावत् सफलं न मन्ये यावत् तस्य समाप्तिः सम्यक् रूपेण न भविष्यति। इत्थं नाटकीयता भवति। नाटकीयतायां बहुश्रमस्य आवश्यकता भवति, यतोहि लैव् रूपेण भवति। चलचित्रेषु इत्थं नास्ति। यदि सम्यक् नास्ति कट् कृत्वा पुनः तस्य चित्रीकरणं जायते। तर्हि इत्थं चलचित्राणि अपि अस्माकं नाट्यशास्त्रस्यैव उत्कृष्टानि रूपाणि सन्ति इति अहं मन्ये। अस्तु, तर्हि अत्र प्रपञ्चः इति। अधुना श्रुतिसाम्यादनेकार्थ योजनं त्रिगतं त्रिह नटादि त्रितया लापः पूर्वरङ्गे तदिश्यते। अत्र अस्ति त्रिगतम् इति। त्रिगतस्य चर्चा पूर्वमपि आगता अस्ति। अर्थात् त्रयः अभिनेतारः रङ्गमञ्चोपरि आगत्य वार्तालापं कुर्वन्ति। तेन वार्तालापेन च कथायाः सूचना दीयते। तर्हि त्रिगतं तदेव त्रिगतम् अत्रापि अस्ति। अत्र त्रिगतस्य भेदद्वयमस्ति। त्रिगतम् एकम् अन्यत् त्रिगतम् अस्ति। श्रुतिसाम्यात् अनेकार्थयोजनं त्रिगतम्। श्रुतिसाम्यात्, श्रुतेः साम्यात्, श्रवणे साम्यता भवेत्। तेन किञ्चित् विशिष्टं वस्तु यदा आगच्छति तदा त्रिगतम् इति। पुनः नटादि तृतीयालापः पूर्वरङ्गे तदिश्यते। पूर्वरङ्गे नटादि तृतीयालापः त्रयाणाम् आलापः त्रयाणां नटानाम् अत्र यत्र आलापः भवति तदपि त्रिगतम् इति उच्यते। इत्थं त्रिगतं द्विविधम्। प्रथमम् अस्ति श्रुतिसाम्यात् अनेकार्थयोजनं त्रिगतम्। श्रुतिसाम्यात् श्रवणेन साम्यता यत्र प्रतीयते, श्रवणद्वारा कर्णेन यत् श्रवणं क्रियते तेन श्रवणेन यत्र साम्यता प्रतीयते पुनश्च अनेकार्थयोजनं जायते। अनेकेषाम् अर्थानां योजनं तेन जायते, तत् त्रिगतम् इति। पुनश्च पूर्वरङ्गे त्रयाणां नटानां वार्तालापः यत्र भवति तदपि त्रिगतम् इति। इत्थं त्रिगतस्य भेदद्वयम्। प्रथमस्य उदाहरणं यथा विक्रमोर्वश्याम् मत्तानां कुसुमरसेन षट्पदानां
शब्दोऽयं परवृत्तनाद एष धीरः कैलासे सुरगण सेविते समन्तात् किन्नर्यः कलमधुराक्षरं प्रगीता मत्तानां कुसुमरसेन षट्पदानां षट्पद इति शब्दः भ्रमराणां कृते षट्पदानि येषां ते षट्पदा तर्हि षट्पदानाम् अर्थात् भ्रमराणां कुसुमरसेन मत्तानां षट्पदा कीदृशाः सन्ति ये कुसुमरसेन पुष्परसेन मत्ताः सन्ति कुसुमरसं पीत्वा ये मत्ताः जाताः सन्ति सैव उल्लेखः अस्ति शिवराज विजयस्य द्वितीय निःश्वासे बहु सम्यक् एकः श्लोकः आगच्छति परन्तु सः श्लोकः अपि मंगलाचरण रूपेण वक्तुं न शक्यते यथा कोऽपि शिवराज विजयस्य प्रथम निःश्वासस्य वाक्यद्वयं मंगलाचरण रूपेण उक्तवान् आसीत् तस्मिन् दिवसे अहम् उक्तवान् आसम् हिंस्रः स्वपापेन विहिंसितः खलः साधु समत्वेन भयात् विमुच्यते इति आसीत् पुनश्च विष्णोर्माया भगवती यया सम्मोहितं जगत् तर्हि विष्णोर्माया भगवती यया सम्मोहितं जगत् इत्येतत् विष्णोर्माया इति शब्दः अस्ति अतः एव मंगलाचरणरूपेण वक्तुं शक्यते परन्तु हिंस्रः स्वपापेन विहिंसितः खलः इत्यत्र मंगलाचरणं नास्ति परन्तु तथैव द्वितीय निःश्वासे यः श्लोकः अस्ति सः मंगलाचरणरूपेण नास्ति परन्तु द्वितीय निःश्वासस्य कथा वस्तुनः किंचित ज्ञानं तेन भवितुमर्हति तत्र विषयः अस्ति कोऽपि स्मरति आं महोदय रात्रिर्गमिष्यति भविष्यति सुप्रभातं भास्वानुदिश्यति हसिष्यति पंकजः श्री इत्थं विचिन्तयति हसिष्यति पंकजः श्री इत्थं विचिन्तयति कोशगते द्विरेफः हा हन्त हन्त नलिनी गजौज्जहार इत्थं विचिन्तयति कोशगते द्विरेफे आं द्विरेफे महोदय सः भ्रमणः अस्ति तस्य प्रेम्णः वैशिष्ट्यमत्र प्रदर्शितमस्ति अहं तु एतस्मिन् अस्य श्लोकस्य भावं यथा स्मरामि तस्य भावस्य अन्तः एव न जायते मत्कृते न जायते तस्य अस्ति किं यत् अस्य कथा अस्ति एकः भ्रमणः अस्ति सः पद्मोपरि उपविष्टः अस्ति वयं जानीमः यत् दिवाकाले कमलः प्रस्फुटितः भवति सायंकाले पुनः संकुचितो जायते कमलिनी रात्रौ प्रस्फुटिता जायते अस्तु तर्हि अस्ति किं यत् भ्रमरः तत्रैव उपविष्टः आसीत् शनैः शनैः सायंकालः आगतः सः तत्रैव बद्धः जातः तस्मिन् कोशगते एव द्विरेफः आबद्धः सः चिन्तयति रात्रिर्गमिष्यति भविष्यति सुप्रभातं भास्वान् उदेष्यति हसिष्यति पंकजश्री सर्वं सम्यक् अस्ति किन्तु हा हन्त हन्त नलिनीं गजौज्जहार तस्मिन् एव समये एकः गजः आगत्य तं कमलं उत्पाट्य बहिः क्षिप्तवान् अधुना किं भविष्यति सः वारं वारं चिन्तयति यत् भवतु नाम कष्टम् अस्ति कष्टं सह्यं यतोहि अहं तु पुष्परसं स्वीकरोमि यदि सः
इष्येत तदा सः तत्र छिद्रं कृत्वा निःसरिष्यति, परन्तु सः न करोति। कथं न करोति? यतोहि प्रेम्णः पराकाष्ठा अस्ति। सः कथे चिन्तयति यत् अनेनैव अहं तु मधुं प्राप्नोमि, एनं कमलम् अहं कष्टं कथं दास्यामि, अतएव भवतु नाम रात्रिर्गमिष्यति, भविष्यति सुप्रभातं, भास्वान् उदेष्यति, यदा पुनः सूर्यः आगमिष्यति तदा हसिष्यति पंकजश्री, कमलस्य शोभा हास्यं करिष्यति, तदा अहं बहिः भविष्यामि। परन्तु भवति किम्, इत्थं सः विचिन्तयति, तस्मिन् समये एकः गजः आगत्य कमलं त्रोटयित्वा बहिः करोति, क्षिपति। अधुना किं भविष्यति? सूर्यः आगमिष्यति, तथापि अधस्तात् तस्य सम्पर्कः भग्नः, अतएव तत्र किं भविष्यति? सूर्यस्य उदयेनापि कमले स्फुटनं न भविष्यति। परन्तु एषः तु सर्वदैव इत्थमेव चिन्तयिष्यति यत् रात्रिः अधुना पर्यन्तं न गता न गता न गता, अन्ते किं भविष्यति? अस्य कल्पना एव कर्तुं शक्यते। इत्थं प्रेम्णः पराकाष्ठा तत्र वर्णिता अस्ति। वस्तुतः तत्र भिन्न प्रकारेण किञ्चित् अस्ति। तत्र भ्रमणस्य उल्लेखः अस्ति, अत्रापि षट्पदस्य उल्लेखक्रमेण तत्र अस्ति यत् षट्पदानां गुञ्जायमानता या अस्ति, तत्र मत्तानां कुसुमरसेन षट्पदानां शब्दोऽयं परभृत नाद एष धीरः। तस्य शब्दः परभृत नाद एष धीरः। एषः परभृत नादः, परभृतस्य नादः इव। परभृत कः? परभृत शब्दस्य कः अर्थः? अस्य मासस्य संस्कृत भारत्या या कोयल भवति, कोयल भवति। संभाषण संदेशस्य अस्मिन् मासस्य यः अंकः अस्ति, पार्श्वे अस्ति सः, तत्र एतस्मिन् विषये विस्तरेण विवेचनम् अस्ति। जुलै मासस्य अयम् अंकः अस्ति, तत्र परभृत शब्दस्य उल्लेखः विस्तरेण केनापि दृष्टः अस्ति। अनेके एतादृशाः सन्ति येषां पार्श्वे संभाषण सन्देशः आगच्छति। अधुना कोरोना कारणात् संभाषण सन्देशः नागच्छत्यपि ऑनलाइन तस्य पठनं कर्तुं शक्यते। अत्र एषः एव शब्दः विस्तरेण विवेचितः अस्ति। परभृत यदि त हलन्त अस्ति तर्हि तस्य कः अर्थः? परभृत इत्यस्य कः अर्थः? अत्र किमस्ति? अस्मिन् श्लोके परभृत त पूर्णतया अस्ति, तर्हि परभृत अर्थात् कोकिलः। किम् अत्र प्रश्नः आगच्छति यत् परभृत त हलन्त यदि अस्ति, तत्रापि किम्
कोकिल इत्यस्य अर्थः आगमिष्यति। किञ्चित् अंशम् अहं श्रावयामि। बहु इत्थं ये शब्दाः मध्ये मध्ये आगच्छन्ति सम्भाषण सन्देशे, तेषां सम्यक् रूपेण अध्ययनं करणीयम्। वस्तुतः अस्य लेखकः सः यः भवति सः अस्ति जनार्दन हेगड़े महोदय। संस्कृत भारती संस्था प्रायः 40 वर्ष पूर्वं स्थापिता। तत्र 3-4 मिलित्वा छात्राः, तस्मिन् समये तु छात्राः एव आसन्, ते छात्राः मिलित्वा संस्कृत भारत्याः स्थापनां कृतवन्तः। तेषु एव महत्वपूर्णः एकः अस्ति, यः सर्वाधिकः महत्वपूर्णः अस्ति, सः अस्ति मान्यः चमू कृष्ण शास्त्री महोदयः। तस्य एकं वाट्सएप पोस्ट अहम् अद्य कृतवान् अस्मि। अत्र अस्माकं वाट्सएप समूहे, अर्थात् साहित्य शास्त्र समूहे मया एषः विषयः दत्तः अस्ति। केन प्रकारेण संस्कृत सप्ताहस्य आयोजनं भवेत् इति यूट्यूब अस्ति तस्य, भवन्तः सर्वे पश्यन्तु तम्। अस्तु, तर्हि सः अस्ति चमुकृष्ण शास्त्री महोदयः। द्वितीयः अस्ति एषः जनार्दन हेगड़े महोदयः। तृतीयः अस्ति विश्वासः, यः बेंगलुरु नगरे निवसति। एते त्रयः तु संभव वस्तुतः बहु विशिष्टाः विद्वांसः सन्ति। तेषु चमुकृष्ण शास्त्री महोदयः अपि स्वयं कथयति यत् जनार्दन हेगड़े महोदयः अस्मासु सर्वाधिकः विशिष्टः विद्वान् अस्ति। सः व्याकरण दृष्ट्या, शब्दशास्त्र दृष्ट्या अतीव उत्कृष्टः विद्वान् अस्ति। सः एव अस्याः पत्रिकायाः सम्पादकः अस्ति। अतः एव भाषा दृष्ट्या एषा पत्रिका संस्कृतस्य अतीव महत्वपूर्णा पत्रिका अस्ति। अत्र अशुद्धीनां संभवतः लेशः अपि न भवति। मुद्रणे अपि तथैव शुद्धता तत्र भवति। तर्हि परभृत् परभृत द्वयोः मध्ये कः भेदः? शिष्यः कथयति, श्रीमन् परभृत नाम कोकिलः खलु? ननु? आचार्यः कथयति, सरलां व्युत्पत्तिम् अवलम्ब्य यदि अर्थः चिन्त्येत तर्हि ज्ञायते यत् परभृत नाम काकः इति। तो हलन्त यदि भविष्यति तर्हि परभृत अर्थात् काकः। परम विभक्ति डूभ्रिय धारण पोषणयोः क्विप् प्रत्यय कृते परभृत शब्दः भविष्यति। तथा ही अमरकोशे अस्ति ध्वंसात्मघोष परभृत बलिभुक् वायसा अपि इति। वायसस्य काकस्य कृते अमरकोशे उक्तमस्ति। शिष्यः कथयति, मया तु पठितं कुमार संभवे 6 सर्गे 2 श्लोकः। चूतयष्टिरिवाभ्यासे मघौ परभृतोन्मुखी इति। तत्र तु परभृत इत्यस्य कोकिलः इत्येव अर्थः ननु? आचार्यः कथयति, परभृत शब्दस्य कोकिलार्थकता नास्ति इति मया न उक्तम्। परभृत तोहलन्त इति अस्ति, तस्यापि अर्थः कोकिलः भवति इत्यस्य खण्डनं नाहं करोमि। सरल व्युत्पत्त्या काकार्थ प्राप्ति इति विवृत्य कोश प्रामाण्यमपि दर्शितम्। परन्तु सामान्य रूपेण परभृत तोहलन्त इति यदा अस्ति तस्य अर्थः काकः एव भवति। कोश अमरकोश दृष्ट्या अपि मया उक्तः एव। भवता दर्शिते उदाहरणे
स्थितः तु न परभृत शब्दः तत्र वस्तुतः परभृत हलन्त नास्ति अपितु परभृत पुल्लिंग पूर्णतया अस्ति तत्र पुनः एकवारं पठामि कुमारसम्भवस्य तम् अंशम् जूत यष्टिरिवाभ्यासे मघौ परभृतोन्मुखी परभृत उन्मुखी अ उ मिलित्वा उ तर्हि अ उ मिलित्वा उ भवति तर्हि अ अस्ति पूर्णतः पूर्ण अस्ति त परभृत अस्ति पुनः उन्मुखी तर्हि परभृतोन्मुखी अतएव आचार्यः कथयति यत् तत्र परभृत हलन्त नास्ति त पूर्ण एव अस्ति अपितु परभृत शब्द तर्हि परभृत्या उन्मुखी तत्र विग्रहवाक्यम् तर्हि शिष्यः कथयति अर्थात् परभृत इति अकारान्तं पदम् अ इत्यनेन परभृत शब्दस्य समाप्तिः भवति तर्हि आचार्यः कथयति आम् परेण काकेन भृतः पोषितः इति अर्थः तत्र कर्मणि क्तप्रत्यय विशेषस्मिन् अमरकोश प्रामाण्येन यथा वनप्रियः परभृतः कोकिलः पिकः इत्यपि परभृतः कथं कोकिलः परभृत कथं कथ्यते कोकिलः बहु वञ्चकः भवति पक्षे सः किं करोति स्वकीयं काकः सर्वाधिकः चतुरः भवति परन्तु काकतः अपि चतुरः भवति कोकिलः सः किं करोति स्वकीयम् अंडं काकस्य अंडोपरि स्थापयति काकाः ये भवन्ति तेषां रक्षणं कुर्वन्ति इदं मत्वा यत् अस्माकम् एव एषः अंडः अस्ति यदा अंडतः कोकिलः बहिः भवति तदा उड्डयनं कृत्वा कोकिल शब्दस्य रवं करोति अतएव कोकिलः स्वकीयान् शावकान् न लालयति तस्य लालनम् अंडरूपेण काकाः कुर्वन्ति अतएव तस्य नाम अस्ति परभृत अन्या यस्य धारण पोषणं कुर्वन्ति भ्री धातु धारण पोषणयोः अस्ति अतएव अन्या जीवा अन्या पक्षिणः यस्य धारणं पोषणं च कुर्वन्ति ते पक्षिणः परभृताः इति अतएव परभृत शब्द कोकिल शब्दस्य अर्थं व्यनक्ति अत्र किमस्ति यत् अन्यैः ते पालिताः भवन्ति इति अतएव परभृत शब्दः अस्ति अस्य विस्तरेण अत्र उल्लेखः अस्ति भवन्तः अपि सर्वे यदि एषा पत्रिका मिलति तर्हि सम्यक् अन्यथा नेट् मध्ये अपि अधुना प्राप्तुं शक्यते संस्कृत संभाषण सन्देशः अस्तु तर्हि परभृत शब्द अत्रापि स एव शब्दः मत्तानां कुसुमरसेन षट्पदानां शब्दोऽयं परभृत नाद एष धीरः कैलासे सुरगण सेविते समन्तात् किन्नर्यः कलमधुराक्षरं प्रगीताः विक्रमोर्वशीय नाटके विक्रमोर्वशीयं नाटकं नास्ति त्रोटकम् अस्ति अस्तु तर्हि मत्तानां कुसुमरसेन षट्पदानां कुसुमरसेन मत्तानां षट्पदानां कुसुम पुष्परसे रसान् पीत्वा ये षट्पदाः मत्ताः भवन्ति तेषां शब्दोऽयम् अयं शब्दः अयं परभृतानादेश धीर अथवा एषः कोकिलानां रवः अस्ति कैलासे सुरगण सेविते समन्तात् कैलास पर्वते कैलास इति शब्दः प्रायः सर्वत्र तालव्य शब्दः प्राप्यते सम्यक् नास्ति कैलास इत्यत्र दन्त्यस भवति केवलं दन्त्यस एव भवेत्
केलास लस् धातु दन्तस अस्ति, अर्थात के यस्य विराजमानता भवति, अतएव कैलासः दन्तस तालव्य सब सर्वत्रापि वयं प्राप्नुमः, सम्यक् नास्ति, अशुद्धम्, अत्र कैलासे अस्ति, दन्तस अस्ति। कैलासे सुरगण सेविते समन्तात् सुरगण सेविते, सुरगणैः सेविते कैलासे समन्तात् चतुर्दिक् विराजमान किन्नरियः कलमधुराक्षरं प्रगीता, अथवा किन्नरीनां किन्नरः इति किं नरः, अत्र किम् इत्यस्य अर्थद्वयं भवति। सकिं सखा साधुन शास्ति योदीपम सकिं प्रभु इत्थं किरातार्जुने प्राप्यते। तर्हि किं सखा अर्थात कुत्सितः सखा, किं प्रभु अर्थात कुत्सितः प्रभु, अथवा किं नरः इत्यत्र किम एषः नरः अथवा किंचित भिन्नः, ऐसा अपि अर्थः। किन्नरः इत्यस्य अर्थः किं नरः, किम एषः नरः अथवा कुत्सितः नरः। तर्हि किन्नरियः, किन्नरी स्त्रियः, किन्नरियः कलमधुराक्षरं प्रगीता, कलमधुर कल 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 यस्य ध्वनिः सुन्दरं भवति, सुन्दरः भवति, तत् कलः इति। कलमधुराक्षरं प्रगीता, किन्नरीभ्यः इदं गीतमस्ति, अथवा किम् अत्र भ्रमणानां गुञ्जायमानता अस्ति, अथवा कोकिलानां ध्वनिः अस्ति, अथवा किन्नर्यः अत्र कैलासे गायनं कुर्वन्ति, इत्थं प्रश्नः आगच्छति। अतएव श्रुतिसाम्यात्, श्रवणे साम्यता अस्ति, त्रयाणां मध्ये साम्यता प्रति भविष्यति, सा भवति किं त्रिगतम् इति, श्रुतिसाम्यात् त्रिगतम्। पुनश्च द्वितीयं त्रिगतम् अस्ति यत् पूर्वरङ्गे त्रयाणाम् आलापः भवति। भवतु नाम एतावदेव, अधुना बहु अधिकः अभवत्, भवतु यावदेव, यावत् अभवत् तावत् अभवत्। अधुना प्रश्नः। महोदय नमो नमः। कथयतु। यथा भवति खलु तथैव भवतु, अधिकं भविष्यति चेत् किमपि तथा उत्कृष्टः न, यथा अधुना भवति तथैव उत्कृष्टम् अस्ति। अरे कारणं यत् अधिकं भवति, भवता यत् स्मृतिः अस्ति तद् अस्माकं समीपे आगच्छति, तदेव अस्माकं कृते अनुकरणीयः अस्ति, बहु अनुकरणीयः अस्ति, सर्वदा एव अस्माकं कृते उपकारी भवति एतत्। अतः मध्ये मध्ये एवं भवेत्। वस्तुतः तत्रूपकं परीक्षार्थं तु भवन्तः सर्वे न पठन्ति, सत्य ज्ञानार्थं भवेत्। जी एव मध्ये मध्ये यत् किमपि आगच्छति, अहं लोभसंवरणं यदा कदापि करोमि, इत्थं नास्ति। सर्वान् विषयान् मम मनसि ये आगच्छन्ति तान् विषयान् न स्थापयामि, परन्तु ये प्रतीयन्ते यत् तेषां विवेचनं भवेत्, तेषां विवेचनं करोमि। अस्तु, भवादृशानां गुरूणां वाक्यम् आप्तवाक्ये भवति खलु, अतः अस्माकं कृते एतद् बहु उपकारी भवति, भवतः यत् अनुभवः वर्तते। अतः मध्ये मध्ये अनुभवानां तत्र भवति वितरणं निश्चयेन भवेत्। अनेनैव तु प्रकारेण भवति। सत्यं, मादृशाः भविष्यन्ति, ते भवन्तः अपि तथैव भविष्यन्ति। सत्यं। अस्माकं गुरवः आसन्,
ते यदा पाठयन्ति स्म अहं स्मरामि पंडित रामचंद्र मिश्र महोदय यथा पाठयति स्म संस्कृत महाविद्यालय पटना नगरे सः कदापि पुस्तकं प्रसार्य न पाठितवान् नैषधीयचरितं षष्ठः सर्गः अस्ति अयं सर्वं तस्य स्मरणे आसीत् सर्वं व्याख्यानं सः इत्थमेव ददाति स्म तादृशः मम गुरवः आसीत् जी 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 प्रणमामि जी न केवलं सः एतादृशः अनेके जी अस्तु रामचल जी किञ्चित् कथयतु अस्माकमपि सौभाग्यमस्ति भवतः सदृशम् अस्माकं गुरवः यावत् त्रिमासं जातं षड्विंशदिनाङ्के त्रिमासं भविष्यत् आदिनं वयं पठामः भवतु नाम अत्र प्रभृतनाद एष धीरः इति शब्दः अस्ति तो अत्र यदा भाषणसन्देशे वयं पठितं प्रभृत यदि हलन्त भवति तर्हि काकः भवति प्रभृत यदि हलन्त न भवति ता शब्दः तर्हि कोकिलः भवति अत्र प्रभृत अनादपि कर्तुं शक्यते किम् सम्यक् रूपेण उच्चारणं परभृत् प्रभृत प्रभृत इति नहीं प इत्यस्य उच्चारणं पूर्णं करोतु परभृत् परभृत हाँ प्रभृत न परभृत् परभृत तो ता यदि हलन्त भवति तर्हि तत्र यदि अनादा भवति तर्हि सम्यक् न भवति तस्य अर्थः काकः अपरभृत् पूर्णं भवति तदा भवति कोकिला परन्तु अत्र उक्तमस्ति यत् परभृत् त हलन्त यदि अस्ति तस्यापि यदि वयं कथयामः तस्यापि अर्थः भवितुम् अर्हति किं कोकिला इति अत्र इदमेव अस्ति अर्थात् परभृत् त हलन्त यदि अपि अस्ति तस्यापि अर्थः कोकिला भवितुम् अर्हति अत्रैव एकां घटनां अहं श्रावयितुम् इच्छामि मया यदा मुद्राक्षरनाटकस्य शास्त्रीयम् अध्ययनम् इति विषयम् अवलम्ब्य PhD शोधकार्यं कृतवान् आसीत् कामेश्वर सिद्धर्भङ्गा संस्कृतविश्वविद्यालयतः मम गुरवः आसन् ये मम शोधगुरवः अपि आसन् ते आसन् पंडित जटाशंकर झा महोदय तेषां पार्श्वे अहं गतवान् तेषां हस्ताक्षरम् आवश्यकम् आसीत् शोधं श्रुतवान् दृष्टवान् तु न यतोहि सः तु मृत्युशय्यायाम् आसीत् सः अहं श्रावितवान् सः उक्तवान् यत् मध्ये मध्ये अशुद्धयः तु सन्ति यत्र तत्र अहम् उक्तवान् यत् मया यावत् मम ज्ञानं तथा मया लिखितं भवतु नाम तर्हि सः उक्तवान् आसीत् यत् अहं मौखिकी परीक्षायाम् इदं सिद्धं करिष्यामि यत् भवता यत् लिखितम् अस्ति तत् सर्वं शुद्धं सः तादृशः वैयाकरणः आसीत् अतएव शब्दशास्त्रिणः अस्माकम् एतादृशाः सन्ति ये अशुद्धम् अपि शुद्धम् अस्ति इति प्रमाणयन्ति तथैव अत्रापि अस्ति परभृत् त हलन्त इति अस्ति तस्यापि अर्थः कोकिला भवति इति प्रमाणयितुं शक्यते इति अत्र उक्तमस्ति समीचीनम् अत्र कैलासविषये तु निदानं जातं मम प्रश्नः अपि आसीत् तत्तु प्रश्नं निदानं जातम् अत्र दारा पुल्लिङ्ग शब्दः अत्र वर्तते परन्तु तत्र आगच्छति मातृवत् परदारेषु तत् दारेषु तो तत्र दारेषु दारा इति पत्नी नहीं अत्र भिन्नं किञ्चित् अस्ति भारतेषु मातृवत् परदारेषु परद्रव्येषु लोष्टवत् आत्मोत्सर्गभूतेषु राम ऐसा स्वामिनः रामदेवः अद्यैव अस्य श्लोकस्य उच्चारणं कृतवन्तः आसन्
तत्र योगासने कुर्वन्नस्ति आम् एषः विषयः तु विवेच्य अस्ति। परन्तु दारा शब्दः यः अस्ति सः पुल्लिङ्गः अस्ति। तर्हि तु भविष्यत्येव भो परदारेषु पुल्लिङ्गः अस्ति न, अत एव परदारासु न भविष्यति परदारेषु भविष्यति इति यथा अहं चिन्तयामि अधुना। दारेषु भवति पुल्लिङ्गं रूपं भवति सप्तमी बहुवचनं भवति, परन्तु अहं चिन्तयामि अर्थदृष्ट्या दारा इत्युक्ते पत्नी भवति अर्थः, अत्र पुल्लिङ्गः अस्ति, अत एव भिन्नता आगच्छति। दारेषु तत्तु रूपदृष्ट्या शुद्धम् अस्ति, यथा बालकेषु दारेषु सत्यमस्ति, दारेषु अस्ति तत्तु सम्यक्, परन्तु अर्थदृष्ट्या भिन्नता आगच्छति। पुल्लिङ्गः अस्ति परन्तु स्त्रीलिङ्गे गच्छति, न स्त्रीलिङ्गे न गच्छति, पत्नी आगच्छति अर्थः, दारा इति पत्नी, अर्थः पत्नी अस्ति। अहं तु मम एक मित्रम् अस्ति यः वैदिकः अस्ति, तम् अहं कथयामि, एषः ज्ञानरञ्जनः जानाति, यत् तं कथयामि हास्येन, यत् भवान् तु वेद ब्रह्म अस्ति, ब्रह्म अस्ति भवान्, ब्रह्म शब्दः नपुंसके, भवतः अनेके पुत्र्यः जाताः सन्ति, तदा कथं नपुंसकः भवान्, इत्थं पुत्राणां जनकः जातः। तमेव दारा शब्दः यद्यपि पुल्लिङ्गः अस्ति, परन्तु दारा स्त्री नारी इत्यस्य वाचकः शब्दः अस्ति। पुनः महोदय कलत्रमपि नपुंसकलिङ्गे। कलत्रः नपुंसकलिङ्गे बहवः शब्दाः एतादृशाः सन्ति, बहवः शब्दाः। अरे पात्रम् अस्ति, वारं वारं पात्रं नपुंसकलिङ्गे उच्यते, तत्र काठिन्यं जायते। पात्राणि, अरे पात्राणि पात्राः भविष्यति, तर्हि शोभनम् उच्चारणे सम्यक् भविष्यति। एते अनेके शब्दाः एतादृशाः सन्ति येषां मध्ये बाधा जायते। अस्तु, एकवारं महोदय पुनः इच्छामि, पूर्वरङ्गस्य अर्थं किं भवति? पूर्वरङ्गः रङ्गात् पूर्वं यत् क्रियते, अर्थात् नाटकस्य प्रारम्भे यत् भवति तत् पूर्वरङ्गम् अस्ति, रङ्गतः पूर्वम्। रङ्गा इति मञ्चं नहीं, मंचोपरि एव तु सर्वं तु मंचोपरि प्रदर्श्यते, परन्तु नाटकस्य आरम्भात् पूर्वं यत् किञ्चित् प्रदर्श्यते तत् पूर्वरङ्गम् इति। पूर्वरङ्गविषये किञ्चित् नाट्यशास्त्रे यदा द्रक्ष्यामि तदा अस्य विस्तरेण विवेचनं करिष्यामि। अधुना एतस्य ज्ञानं तथा नास्ति, यतोहि नाट्यशास्त्रं बृहत्, यत् मया तु प्रदर्शितम् एव अस्ति। कः एतादृशः भविष्यति यः सर्वं ज्ञास्यति नाट्यशास्त्रम्। अत एव पूर्वरङ्गविषये तादृशी स्पष्टता नास्ति, परन्तु पूर्वरङ्गम् इत्यस्य अभिप्रायः एषः एव अस्ति यत् नाटकात् पूर्वं यत् किञ्चित् भवति तत् पूर्वरङ्गम् इति। भवतु, अद्य तु 10 निमेषाः अधिकाः जाताः। महोदय शान्तिमन्त्रं कुर्मः। श्रीमन्तः रामचल महोदय। करोमि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। शोभनम्। नमो नमः। नमो नमः महोदय। प्रणमामि सर। प्रणामः, स्वः मिलामः।